हरिः ॐ वयग्गुं सोमव्रते तव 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 मनस्तनूखुबिभ्रताः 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 प्रजावन्तः सचेमहि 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 एकते रुद्रभागाः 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 सहस्वसराम्बिकया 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 तञ्जुखस्वस्वाहैखते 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 रुद्रभाग आखुस्ते पशुः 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 अवरुद्रमदीमहिषव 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 देवं त्र्यम्बकं देवं त्र्यम्बकं देवं त्र्यम्बकं देवं त्र्यम्बकं देवं त्र्यम्बकं देवं त्र्यम्बकं देवं त्र्यम्बकं
देवं त्र्यम्बकं देवं त्र्यम्बकं यथा नो वस्यसस्करद्यथानः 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 श्रेयसस्करद्यथानोऽव्यवसाययात् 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 भेखजमसि भेखजङ्गवेश्वाय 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 पुरुखाय भेखजम् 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 सुखं मे खाय मेख्यै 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 त्र्यम्बकं जजामहे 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 सुगन्धिं पुष्टिवर्धनम् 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 उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान्
उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् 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 त्र्यम्बकं जजामहे त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् सुगन्धिं पतिवेदनम् सुगन्धिं पतिवेदनम् सुगन्धिं पतिवेदनम् सुगन्धिं पतिवेदनम् सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनान् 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 दितो मुक्षीयमामुताः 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 एतत्ते रुद्रावसन्तेन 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 परो मुजवतोतिः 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 अवततधन्वापि नाकावसाः अन अवततधन्वापि नाकावसाः अवततधन्वापि नाकावसाः अवततधन्वापि नाकावसाः अवततधन्वापि नाकावसाः अवततधन्वापि नाकावसाः अवततधन्वापि नाकावसाः कृत्तिवासा अहिगुं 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 सन्नः शिवोतिः सन्नः शिवोतिः सन्नः शिवोतिः सन्नः शिवोतिः सन्नः शिवोतिः
सन्नः शिवोतिः सन्नः शिवोतिः सन्नः शिवोतिः त्र्यायुखञ्जमदग्नेः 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 कश्यपस्य त्र्यायुखम् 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 जद्देवे कुत्र्यायुखं तन्नो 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 अस्तु त्र्यायुखम् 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 शिवो नामासि स्वधीतिस्ते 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 पिता नमस्ते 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 अस्तु माहिगुंसीः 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 निवर्तयाम्यायुखेन् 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 निवर्तयाम्यायुखेन्नाद्याय प्रजननाय नाद्याय प्रजननाय नाद्याय प्रजननाय नाद्याय प्रजननाय नाद्याय प्रजननाय नाद्याय प्रजननाय नाद्याय प्रजननाय रायस्पोखाय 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 सुप्रजास्त्वाय सुवीर्जाय
सुप्रजास्त्वाय सुवीर्याय सुप्रजास्त्वाय सुवीर्याय सुप्रजास्त्वाय सुवीर्याय सुप्रजास्त्वाय सुवीर्याय सुप्रजास्त्वाय सुवीर्याय सुप्रजास्त्वाय सुवीर्याय। हरि ओम।